కూర్చోండి. పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మణే నమః. యశోనామ రూపాభ్యాం ఏ దేవీ సర్వమంగళయుతం లాభం శేషాన్ గురు శేషాన్ పరాభవం ఆపదాపంతారం దాతారం సర్వసంపదం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యం. శ్రీ లక్ష్మీనారాయణాభ్యా నమః, ఉమామహేశ్వరాభ్యా నమః, వాణీ హిరణ్యగర్భ్యా నమః, సచేపురంధ్రభ్యా నమః, రుద్రదేవశిష్టాభ్యా నమః, శ్రీ సీతారామాభ్యా నమః. ముహూర్తరస్త ఉత్తిష్టంత భూతుషా చేతిష్యమి విరోధేన బ్రహ్మకర్మ సమారాభే ఓం ఓం భవావకు స్వామౌన్యనం తపవకం సవిత్రవేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. మమ ఉపాత్త సమస్త దివిదక్షిణ ద్వారా పరమేశ్వర ప్రీత్యర్థం शुभे सोन्मुहूर्ते श्वेतावरः कल्पे वैपन्मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरु दक्षिणद्भागे श्रीरङ्गे उत्तरदेशे कृष्णा गोदावरी अवुर्मध्यदेशे भगवत्सन्निधौ भगवत्कैङ्कर्यार्थं भगवत्कैङ्कर्यरूपेण अस्मद् श्री क्रोधनामसंवत्सरे उत्तरायणे ग्रीष्म ऋतुः ज्येष्ठमासे शुक्लपक्षे सप्तम्यां वासरः शुभवासरः गुरुवासरः शुभवासरः शुभनक्षत्र शुभयोगे शुभकर्ण एवं गुणविशिष्टायाम् अस्मद्गोत्रभवस्य अच्युतगोत्रभवस्य रमा सत्यानन्तरं देशस्य नित्योत्सव पञ्चोत्सव ऐनोत्सव अज्वारि चौत्रि कल्याणमन्त यजमानस्य गोत्रभवस्य अच्युतगोत्रभवस्य रमा सत्यानन्तरं देशस्य नित्योत्सव पञ्चोत्सव ऐनोत्सव अज्वारि चौत्रि कल्याणमन्त यजमानस्य गोत्रभवस्य पैड बलगोत्रभवस्य कृष्णमूर्तिरामदेश धर्मपत्नी च हेमबिन्दुरामदेश धर्मपत्नी च सा कुटुंब सपरिवार क्षेमसूर्यभय आयुरारोग्य सूर्याभिवृद्धिरस्तु. सूर्यकिरणामदेश विद्याभिवृद्धिरस्तु. चंद्रकिरणामदेश विद्याभिवृद्धिरस्तु. चिरंजीवी सुखी भव. अस्म यजमानस्य गोत्रभवस्य धनंजय गोत्रभवस्य विजयलक्ष्मीदेशस्य धर्मपत्नी च सह कुटुंब सपरिवार क्षेमसूर्यभय आयुरारोग्य ऐश्वर्यदृष्टि. बंगाराजनमदेशस्य धर्मपत्नी च सह कुटुंब सपरिवार क्षेमसूर्यभय आयुरारोग्य ऐश्वर्यदृष्टि. वसुनाळ गोत्रभवस्य वेंकटेश्वररेड्डीदेशस्य धर्मपत्नी च सप्तसद्भाद्रक्षेमसूर्यभय आयुरारोग्य ऐश्वर्यदृष्टि. नागमनामदेशस्य सौभाग्यवती भव. वंशाभिवृद्धिरस्तु. इक्ष्वाकुगोत्रभवस्य वनम पद्मावतीनामदेशस्य मनोवाञ्छाफलसिद्धिरस्तु. धर्मपत्नी च षट्कारिसिद्धिरस्तु. काश्मीरगोत्रभवस्य माणिक्यम्बनामदेशस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. काश्मीरगोत्रभवस्य केएस दीक्षितनामदेशस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. संपूर्ण आरोग्यमस्तु. काश्मीरगोत्रभवस्य रामजोगेश्वर भास्कर शर्मनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. आरोग्यमस्तु. पैडबलगोत्रभवस्य सौजन्यनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. संपूर्ण आरोग्यमस्तु. सीतारामलक्ष्मणनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. दिग्विजयाभिवृद्धिरस्तु. वंशाभिवृद्धिरस्तु. पूजिता उषा साई लक्ष्मीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. पैडबलगोत्रभवस्य देवी सत्यनारायणनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. दिग्विजयाभिवृद्धिरस्तु. डी दाक्षायणीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. आरोग्यमस्तु. पैडबलगोत्रभवस्य नागमणीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. काश्मीरगोत्रभवस्य लक्ष्मीभद्रीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. पैडबलगोत्रभवस्य रामसत्यवतीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. आत्रेयगोत्रभवस्य सूर्यकुमारीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. अक्षत्रगोत्रभवस्य कोदण्डपाणिनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. पालुट्रगोत्रभवस्य चल्लम्मनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. रेचर्लगोत्रभवस्य सुनीतानामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. दिग्विजयाभिवृद्धिरस्तु. काश्मीरगोत्रभवस्य पणिरामनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. भारद्वाजगोत्रभवस्य बालभास्करनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. पैडबलगोत्रभवस्य कृष्णमूर्तिनामधेयस्य हेमबिन्दुनामधेयस्य धर्मपत्नी च मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. नागलगोत्रभवस्य लक्ष्मीनामधेयस्य मनोवाञ्छाफलसिद्धिरस्तु. मनस्सङ्कल्पसिद्धिरस्तु. जयकासिद्धिरस्तु. काश्मीरगोत्रभवस्य
भारतीदेवी नाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु नागलगोत्रवस्य लक्ष्मणं देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु आम्रफलगोत्रवस्य त्रिमूर्तिसिद्धं देश्य मनोवांఛबलसिद्धिरस्तु जयकासिद्धिरस्तु आम्रफलगोत्रवस्य त्रिमूर्ते रेड्डिनाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु पैडबलगोत्रवस्य उषानाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु नाबेलगोत्रवस्य सुजातानाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु पैडबलगोत्रवस्य श्रीदेवीनाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु पैडबलगोत्रवस्य सुब्बय्यनाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु रामक्कनाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु पैडबलगोत्रवस्य नरसिंहराम देश्य मनोवांఛबलसिद्धिरस्तु जयकासिद्धिरस्तु पैडबलगोत्रवस्य पीवी सत्यनारायण देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु पैडबलगोत्रवस्य ललितानाम देश्य लक्ष्मणं देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु धनंजय गोत्रवस्य विजयलक्ष्मणं देश्य सहकुटुंबस्य सपरिवारस्य क्षेमस्यैव ऐरारोग्यैश्वर्यस्तु रामचंद्रराजुनं देश्य मनोवांఛबलसिद्धिरस्तु शांतिनाम देश्य मनोवांఛबलसिद्धिरस्तु जयकासिद्धिरस्तु पैडबलगोत्रवस्य सुब्बय्यनाम देश्य मनोवांఛबलसिद्धिरस्तु रामक्कनाम देश्य मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु जयकासिद्धिरस्तु तम सत्यान संरक्षंत इष्टकार्यासिद्धिरस्तु मनोवांఛबलसिद्धिरस्तु सुब्बय्यनाम देश्य रामक्कनाम देश्य वंशाभिवृद्धिरस्तु जयकासिद्धिरस्तु विजयलक्ष्मी देश्य महा असाकुटुंब मनोवांఛबलसिद्धिरस्तु मनस्संकल्पसिद्धिरस्तु जयकासिद्धिरस्तु इष्टकार्यासिद्धिरस्तु धर्म अर्ध काम मोक्ष चतुर्विध फलप्रसादसिद्धिरस्तु दिग्विजयाभिवृद्धिरस्तु व्यापाराभिवृद्धिरस्तु वंशाभिवृद्धिरस्तु अखंड कोटिलाभसिद्धिरस्तु अखंड कीर्ति प्राप्तिरस्तु ये ग्रह हरिशिष्टानेषु आया ग्रह सांत्यर्थम इष्टकार्यासिद्धिरस्तु तम सत्यान स्वामी अनुग्रहकटाक्षसिद्धिरस्तु तम सत्यान समदाताभ्य देवेभ्यो नमो नमः ध्यायामि ज्ञानं समर्पयामि आवाहयामि आभूं समर्पयामि आसनं समर्पयामि पादयो पाद्यं समर्पयामि हस्तय अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि धूपमाग्रापयामि दीपं ज्योति परब्रह्म दीपेन वरदा दीपं संध्या दीपं सरस्वतीं धूपदीपान्तरं शुद्धाचमनं समर्पयामि दिव्यश्री चंद्रम समर्पयामि ओं प्रभृत्यै नमः ओं विकृत्यै नमः ओं विद्याय नमः ओं सर्वभूतैकप्रदाय नमः श्रद्धाय नमः विभूतये नमः सुरभये नमः परमात्माय नमः वाञ्छाय नमः पद्माय नमः पद्माय नमः शुचये नमः स्वाय नमः स्वधाय नमः सुधाय नमः धान्ये नमः हिरण्ये नमः लक्ष्मी नमः नित्यपुष्टाय नमः विभवे नमः आदित्याय नमः देव्यै नमः जप्ताय नमः लोकस्वाक विनाशनाय नमः धर्मनिलये नमः करुणाय नमः लोकमात्राय नमः पद्मप्रिये नमः पद्महस्ताय नमः पद्माक्षाय नमः पद्मसुन्दराय नमः पद्मनाभप्रिये नमः रमाय नमः पद्ममालांबरे नमः देवी नमः पद्मिने नमः पद्मगंधाय नमः पुण्यगंधाय नमः सुप्रसन्नाय नमः प्रसादात्मकाय नमः प्रभाय नमः चंद्रभद्राय नमः चंद्राय नमः चंद्रसहोदराय नमः चतुर्भुजाय नमः चंद्ररूपाय नमः इंद्रियाय नमः इंद्रक्षेत्राय नमः मालार्जनाय नमः पुष्टाय नमः शिवाय नमः सेवकराय नमः सत्याय नमः विमलाय नमः विश्वजनाय नमः दुष्टाय नमः दारिद्र्यनाशाय नमः प्रीतिपुष्टाय नमः शान्ताय नमः शुक्लमालांब्रिये नमः श्रिये नमः भास्कराय नमः बेलवनाय नमः वराय नमः ईश्वराय नमः सुंदराय नमः उदररागाय नमः मरडे नमः यामाय नमः धनदाजिकाय नमः सिद्धाय नमः दिव्याय नमः श्रवणस्वाम्याय नमः शुभप्रदाय नमः शुभात्माय नमः वरलक्ष्म्याय नमः वसुप्रदाय नमः शुभाय नमः हिरण्यप्राकाराय नमः समुद्रतनय नमः जयाय नमः मंगलाय नमः सर्वप्रदवाय नमः नवदुर्गाय नमः महाकालय नमः ब्रह्म विष्णु शिवात्माय नमः त्रिकालजनसम्पन्नाय नमः भुवनेश्वराय नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय विष्णु मधुसूदनाय नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुं प्रचोदयात् धूपमाग्रापयामि धूपोऽयं धूपलवं धूपं प्रतिगतां साक्षात् दीपं दर्शयामि धूपदीपान्तरमुखे शुद्धाचमनं समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि धूपोऽयं धूपलवं धूपं प्रतिगतां साक्षात् दीपं दर्शयामि धूपदीपान्तरमुखे शुद्धाचमनीयं समर्पयामि सचिन गत्वानि परिशिंचामि अमृतमस्तमृतपितामस्य कदलीफल नारिकेलं समर्पयामि कलकन्दनैवेद्यं समर्पयामि ओं प्रणय स्वाहा वनय स्वाहा वनय स्वाहा उदनय स्वाहा समनय स्वाहा मध्ये मध्ये पानीं समर्पयामि हस्तं प्रक्षालयामि पादं प्रक्षालयामि शुद्धाचमनीयं समर्पयामि
కర్పూర నీరాంజనం సమర్పయామి. శ్రీకాంతాయ కళ్యాణనిధే నిర్వేజ్రాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. మంగళం కౌశలేంద్రాయ మహనీయ గుణాత్మజే చక్రవర్తి ధనుంజాయ సార్వభౌమాయ మంగళం. మంగళాశాసన మదాచార్య పురోగవై సర్వేస్తపురరాజాయ వై సత్పురుతాయ సుమంగళం. నీలాచల నివాసాయ నిత్యాయ పరమాత్మనే సుభద్ర ప్రాణనాదాయ జగన్నాథాయ మంగళం. సచిష్టామాలిక గంధభద్రజిష్ణువే విష్ణుచిత్త ధనుంజాయ గోదాయ నిత్యమంగళం. శ్రీనగరేవాయ ధిమ్హే తన్నో విష్ణుం ప్రచోదయాత్. दाता पुरुषाजमुदा विहारः शक्रप्रविद्वान् प्रशिरसः तमेव विद्वान् अमृतः भवते. धान्यपन्दम् अगिनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विस्मृता परमानित्यं विश्वं नारायणं हरिं विश्वमे वेदं पुरुषस्तमुपजे पतिं विश्वासितं शाश्वतं शिवमर्चितं नारायणं महाज्ञेयं विश्वात्मानं परायणं. नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपर ब्रह्मतत्त्वन्नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः. यच्चिकिञ्चित् सर्वं दृश्यते सूर्येतलपुव अन्तर्वेत् सर्वं व्याप्ति नारायणस्तुतः. अनन्तमव्यं गविकं समुद्रयन्तं विश्वशम्भुवं पद्मकोशहृदयाञ्च प्रचोदकम् अधोनिष्ठं प्रतिष्ठते ज्वालमालाखं भातिं विश्वास्यन्तमहं तकं सन्ततकं शलाभिस्तनभ्यः तस्य कोशनैवं तस्यान्ते सुसृगं सोष्मं तस्मिन्नारायणं प्रतिष्ठितं. तस्य मध्ये वह्निशिखाय अनियोद्धव व्यवस्थित नीलतमज्जल्दे केवासुर निवारसुखवतन्विपीतावास तृणपमा. तस्य शिखाय मध्ये परमात्मा व्यवस्थित स ब्रह्म सह शिवसेन्द्रदि सूक्ष्मस्वराट राजाधिराजाय प्रसन्नवदस्ताहिरे. नमो वै श्रवणाय कूर्मे समे कामान् कामकामायवं कामेश्वर वै श्रवणादिधात् भैरवै श्रवणाय महाराजाय नमः. ओं तद्ब्रह्म ओं तद्वायु ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पूर्णमः. अन्तर्वै ज्वालमालाकृतं तस्यान्ते सूक्ष्मं तस्मिन् नारायणं प्रतिष्ठितं ऋतुकं सत्यं पुरुषं कृष्णमिङ्गळम् ओद्भरति विरूपाक्षाय विश्वरूपाय वै नमो नमः. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुं प्रचोदयात्. सर्वे जनाः सुखिनः भवन्तु समस्त सन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यसन्मङ्गलानि भवन्तु. पैडबलगोत्रभवस्य कृष्णमूर्तीनां देशस्य हिमबिन्दूनां देशस्य धर्मपत्नी च सह कुटुम्बस्य सपरिवारक्षेमस्थैर्यवयायुरारोग्यैश्वर्यदृष्टु सकल परिवार रमासहित सत्यनारायण स्वामी अनुग्रहकटाक्षसिद्धिरस्तु. कृष्णमूर्ति परिवारं अभिवृद्धिरस्तु దిగ్విజయాభివృద్ధిరస్తు. అమ్మ విజయలక్ష్మి గారికి మీ కుటుంబం అంతా ఆయురారోగ్య ఐశ్వర్యాలతో ఉండాలని, మీరు ఇలాగ ఎన్నో దాన ధర్మాలు చేస్తూ ఉండాలని, ఎప్పుడూ కూడా మీ చెయ్య పైన ఉండాలని మా రమాసతి సత్యనారాయణ స్వామిని నేను కోరుకుంటున్నాను. మీకు ఆ సంపూర్ణ ఆరోగ్యం ఇచ్చి ఎన్నో దాన ధర్మాలు చేసి ఎంతోమందిని మీరు ఉద్ధరించాలని, మీ పేరు చిరస్థాయిగా ఉండిపోవాలని మనస్ఫూర్తిగా ఆ సత్యనారాయణ స్వామిని కోరుకుంటున్నాను. అలాగే సుబ్బయ్య గారి కుటుంబానికి కూడా మంచి జరగాలని, వాళ్ళందరూ కూడా చక్కగా ఆనందంగా ఉండాలని, దాన ధర్మాలతోటి చక్కగా ఉండాలని, మీ పేరున 10 మంది బతకాలని నేను మనస్ఫూర్తిగా రమా సత్యనారాయణ స్వామిని కోరుకుంటున్నాను.